ओखधे खनिता जस्मै च तवाखनाम्यहम्मा अथोत्वं दीर्घायुर्भूत्वा शतवलेशाभिरोहतात। ॐ चन्दनस्य महत्पुण्यं पवित्रं पापनाशनम् आपदां हरते नित्यं लक्ष्मी तिष्ठति सर्वदा। हस्ते पुष्पाणि गृहीत्वा प्रार्थयेत। ॐ मा प्रतत विष्णुस्तावते वीर्येण मृगो नाभीमाः कुचरो गिरिष्ठाः जस्योरुकुतरे घुद्विकरामाणे ख्वाधिक्षीयन्ति भुवना निविशवाः। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। श्रीमद्गुरुचरणकमलेभ्यो नमः। ध्यायामि ध्यानार्थे पुष्पाक्षतां समर्पयामि। समर्जनं विधेयः। ॐ मा सहस्रशीरेखा पुरुखाः सहस्राक्षाः सहस्रपात सभूमिग्नो सर्वात् स्मृतवातिष्ठद्दशाङ्गुलं पुरुख एवेदग्नो सर्वं जद्भूतं गच्छ भाव्यं उतामृत तपस्येशानो जदन्ने नातिरोहति एतावानस्य महिमा तोज्या यावुश्च पुरुखः पादोऽस्य वृषभा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत् पुरुखः पादोऽस्येहा भवत् पुनः ततोऽभ्यखवन् व्यकरामत्साशनानशने अधि ततो विराड जायत विराजो अधिपुरुखः स जातो अत्यार्च्यत पश्चात् भूमिमथो पुरः तस्माद् यज्ञात् सर्वभूताः सम्भृतं प्रेखद जियं पशुस्तांश्चकरे पायप्रिया नारण्याग्राम्याश्च जे तस्माद् यज्ञात् सर्वभूता रेचाः सामानि जत्नीरे छन्दाकोशि जत्नीरे तस्माद्याजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो